यस्य चैतन्यमात्रेण स्फुरन्ति स्वयमेव हि वाचश्चतुर्विधाः पुंसां भावयेतं महेश्वरम्। संस्कृतरक्षणपोषणादिकम् अस्माकं संस्कृत्यर्थम् अत्यन्तमुख्यं भवति। सर्वे भवन्तु सुखिनः इति भावनाधारेण भवति अस्माकं संस्कृतिः, भारतीयसंस्कृतिः, सनातनसंस्कृतिः। तस्याः संस्कृत्याः सर्वे ग्रन्थाः, सर्वाणि शास्त्राणि प्रायशः संस्कृतभाषायाम् एव भवन्ति। यद्यपि अनुवादाः सन्ति तथापि मूलग्रन्थस्य मुख्यत्वं तदवगत्य एव सर्वं सार्थं भवति। तस्मात् संस्कृतपाठः अतीव मुख्यः। संस्कृतरक्षणार्थं पोषणार्थं च केचन सुशीलाः साधवः तल्लघूकरणार्थं महाप्रयासं कुर्वन्ति। अस्माकं श्री स्वामिनाथ आत्रेय स्वामिपादैः उच्यते लघूकरणम् अन्यत् लाघवम् अन्यत् इति। लघूकरणार्थं ये प्रयत्नं कुर्वन्ति ते प्रयत्नं कुर्वन्तु। लाघवार्थं कैश्चित् प्रयत्नं करणीयं, तदपि मुख्यं। पाणिनीयमतेनैव लघूकरणं प्रायशः क्रियते तैः। संस्कृतलाघवं च पाणिनीयमतेनैव अस्माभिः कर्तुं शक्यते। संस्कृतलाघवार्थं श्रीप्रेमिकग्रन्थाः अत्यन्तम् उपकाराय भवेयुः इत्यत्र कोऽपि न संशयः। बालानां कृते बालपाठार्थम् अत्र प्रेमिकग्रन्थेषु भक्तिपाठः अस्ति। तदनन्तरं रुक्मिणीपरिणयकाव्यं, जानकीविजयकाव्यं, राधिकाविलासचम्पूः, वसन्तोत्सवनाटकम् इति इमानि लघुकाव्यान्यपि, यद्यपि लघुकाव्यानि तथापि महाकाव्यानि सन्त्येव। यद्यपि काव्यानि लघूनि तथापि येषु ग्रन्थेषु विषयः अत्यन्तगम्भीरः एव भवति। एवमेव लघुस्तोत्रमाला, बृहत्स्तोत्रमाला इति स्तोत्रमालाद्वयं भवति। तत्र बृहत्स्तोत्रमालायां रामकथामृतसारस्तु रामायणविषयविचारः, स्तोत्ररूपः विचारः। भारतकथामृतं सङ्ग्रहेण भारतकथा कथनं भवति। सुलभतया भारतकथा अवगतिः भवति। भारतकथा तु बृहति। तादृश बृहत्कथा अत्र सङ्ग्रहेण सरलतया उच्यते। एवं भक्तपुरीशस्तवः इति शिवविषयस्तोत्रग्रन्थः शैवपुराणानां सारः अयं ग्रन्थः। एवमादि बहवो ग्रन्थाः बृहत्स्तोत्रमालायाम् आगच्छन्ति। तदनन्तरं शास्त्रप्रवेशः। साहित्यार्थं गोविन्दकथामृत अलङ्कारशास्त्रमस्ति। भगवद्विषयभूत अलङ्कारशास्त्रमिदम्। एवं वृत्तशतकादीनि भगवद्विषयाणि सन्ति। तथा च साहित्यादनन्तरं मीमांसाविषये, न्यायविषये च प्रेमिकेन्द्रगुरोः ग्रन्थाः सन्ति। न्यायनलिनी, मीमांसामञ्जरी, व्याकरणविषये शब्दरूपनिरूपणम् इति ग्रन्थस्य नाम।
इदं सर्वं भक्त्युपकारकं भवति। एवं भक्ति अनुभूत्या एतेषां ग्रन्थानाम् अध्ययनं, तदनन्तरं वेदान्तविषयः सरलग्रन्थः वेदान्तप्रवेशाय वेदान्तकल्पकफलमिति, अनन्तरं शङ्करभगवत्पादानां हृदयज्ञानाय आचार्यहृदयम् इति महान् ग्रन्थः प्रवृत्तः। इमे सर्वे शास्त्रग्रन्थाः। एवं वैष्णवसंहिता इति इतिहासग्रन्थोऽपि अस्ति। दिव्यदेशवैभवं तथा बृन्दावनमाहात्म्यम् इति पुराणद्वयम् अस्ति। बहूनि कीर्तनानि अपि सन्ति, सहस्रशः। कृष्णविषये गोविन्दशतकं, राधिकाशतकं, युगलशतकं, माधवशतकम् इति कीर्तनानि, रामविषये राघवशतकमिति, दिव्यदेशानां विषये कीर्तनावलिरिति, अन्येषां तीर्थानां क्षेत्राणां विषये तीर्थशतकमिति। इमे सर्वे ग्रन्थाः प्रेमिकमहोदधेः उत्पन्नाः। एतेभ्यः ग्रन्थेभ्यः कथं संस्कृतं पठितव्यम् इति बहूनि तन्त्राणि विरचय्य प्रेमिकग्रन्थद्वारा संस्कृतपाठनम् अस्यां प्रेमवाण्यां क्रियते इति अस्माकं महान् प्रमोदः। श्री गुरुराजः प्रेमिकवत्सलः, प्रेमिकेन्द्र गुरुवर्याणां वात्सल्यपात्रभूतः। तादृशः गुरुराजः इमां प्रेमवाणी संस्थां गुरुकृपया तथा भगवदनुग्रहेण च सम्यक् चालयति। तत्र प्रेमिकग्रन्थान् अधिकृत्य प्रेमिकग्रन्थ आधारेण संस्कृतं पाठयति च। तद्वारा प्रधानतया भगवद्भक्तिः भवति, संस्कृतिः भवति, चित्तशुद्धिः भवति, भगवत्कृपा भवति। एवं भगवत्कृपया चित्तशुद्ध्या भगवत्तत्त्वज्ञानं च प्रेमिकग्रन्थेन तत्पाठनेन श्रद्धया तत्पठनेन च अध्ययनेन च भवतु इति भगवन्तं श्रीरामचन्द्रं प्रार्थयामः। ये अत्र पठन्ति तेषाम् ऐहिक आमुष्मिक क्षेमार्थं च तेषां भक्तिवृद्ध्यर्थं च श्रीरामचन्द्रं प्रार्थयामः। राम राम राम। हरे रामेति कृष्णेति नामसंकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। राम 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 राम। सीतारामस्वरूपिणीं श्रुतिरमां व्याख्यान्तमत्यद्भुतम् प्रज्ञां प्रेममयीं कथां ह्यतिपिबन्तं पाययन्तं च नः वाण्या प्रेमिकमेव सद्गुरुवरं संवेशयन्तं मयि नोनूये हृदयं स्वयं हि प्रविशन्तं रङ्गनाथं गुरुम्. I exceedingly salute my Guru, Dr. Ranganji Anna, who narrates wonderfully the divine story
which is an embodiment of Bhagavan Rama and Goddess Sita. The story that exalts the splendor of the Vedas, that which is intellectual and drenched in prema. I reverentially bow to the one who not only drinks the nectar of Ramayana, but also makes us experience the same bliss. I offer my salutations to Ranganna, who, by engaging us with his Prema Vani, that is compositions of Sri Sri Anna, permeates along with Premika into my heart. Samjnapayan Premika Sadgurum Vai Samvapayan Premika Bhakti Meva Samshravayan Premika Ramagatham Samskurvatam Premika Balakannaha. O Guru Ranganji Anna, refine us who are the Premika Balakas by making us know who Sadguru Premika is, by sowing Premika Bhakti, and by making us listen to Premika Ramayana. Mamapyaham samskrita balakamscha samarpaye tvaccharanaravindeem Tvameva satyam hyanuyama nityam marge gurorno nayata sadasman. I offer myself along with my other Samskrita Balakas at your lotus feet. Certainly, we will follow only you. Please always lead us in our Sadguru's way. Itham Asmat Guruvarya Shri Krishna Premi Swami Putravaryanam Shri Ranganji Anna Ityakhyanam Ramayana Parayananam Shri Ranganatharyanam Evam Janani Mahatinam Cha Charana Kamalayoho Premavani Ityakhya Samskrita Pathashalayaha Abhivruddhyartham Anugraham Yachamanena Samskrita Sisevishuna Gururajena Maya Samarpyamanam Idam Pranati Nivedanam.